ॐ श्री गणेशाय नमो नमः। ॐ शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभिप्रेतार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नच्छिदे तस्मै श्रीगणाधिपतये नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुः साक्षात् महेश्वरः। गुरुरेव जगत्सर्वं तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमामि सद्गुरुं शान्तं प्रत्यक्षं शिवरूपिणं शिरसा योगपीठस्थं धर्मकामार्थसिद्धये। ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोः पदम् शास्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोः कृपा। यो गुरुः स शिवः प्रोक्तो यः शिवः स गुरुः स्मृतः। उभयोरन्तरं नास्ति गुरोरपि शिवस्य च। यस्य स्मरणमात्रेण ज्ञानम् उत्पद्यते स्वयं स एव सर्वसम्पत्ति तस्मै श्रीगुरवे नमः। नमस्ते गुरवे तस्मै इष्टदेवस्वरूपिणे यस्य वागामृतं हन्ति विषं संसारसंज्ञकम्।